द्वितीयस्कन्धः अथ प्रथमोऽध्यायः। श्रीशुक उवाच वरीयानेशते प्रश्नः कृतो लोकहितं नृप आत्मवित्सम्मतः पुंसाम् श्रोतव्यादिषु यः परः। वरीयानेशते प्रश्नः कृतो लोकहितं नृप आत्मवित्सम्मतः पुंसाम् श्रोतव्यादिषु यः परः। श्रोतव्यादीनि राजेन्द्र नृणाम् सन्ति सहस्रशः अपश्यतामात्मतत्त्वम् गृहेषु गृहमेधिनाम् निद्रया ह्रियते नक्तम् व्यवायेन च वावयः दिवाचार्ते हया राजन् कुटुम्बभरणेन वा देहापत्यकलत्रादिषु आत्मसैन्येषु असत्स्वपि तेषाम् प्रमत्तो निधनम् पश्यन्नपि न पश्यति। तस्मात् भारत सर्वात्मा भगवान् ईश्वरो हरिः श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यश्चेच्छता भयम्। एतावान् साङ्ख्ययोगाभ्याम् स्वधर्मपरिनिष्ठया जन्मलाभः परः पुंसाम् अन्ते नारायणस्मृतिः। एतावान् साङ्ख्ययोगाभ्याम् स्वधर्मपरिनिष्ठया जन्मलाभः परः पुंसाम् अन्ते नारायणस्मृतिः। प्रायेण मुनयो राजन् निवृत्ता विधिषेदतः नैर्गुण्यस्था रमन्ते स्म गुणानुकथने हरेः। इदम् भागवतम् नाम पुराणम् ब्रह्मसंहितम्। इदम् भागवतम् नाम पुराणम् ब्रह्मसंहितम्। अधीतवान् द्वापरादौ पितुर्द्वैपायनादहम् परिनिष्ठितोऽपि नैर्गुण्य उत्तमश्लोकलीलया गृहीतचेता राजर्षे आख्यानम् यदधीतवान् तदहम् तेऽभिदास्यामि। महापौरुषिको भवान् यस्य श्रद्धतताम् माशु स्यान्मुकुन्दे मतिः सति। एतन्निर्विद्यमानानाम् इच्छताम् अकुतो भयम् योगिनाम् नृपनिर्णीतम् हरेर्नामानुकीर्तनम्। एतन्निर्विद्यमानानाम् इच्छतामकुतो भयम् योगिनाम् नृपनिर्णीतम् हरेर्नामानुकीर्तनम्। किम् प्रमत्तस्य बहुभिः परोक्षैर्हायनैरिह वरम् मुहूर्तम् विदितम् घटेत श्रेयसे यतः। खट्वाङ्गो नाम राजर्षिः ज्ञात्वेयत्तामिहायुषः मुहूर्तात् सर्वमुत्सृज्य गतवान् अभयम् हरिम्। तवाप्येतर्हि कौरव्य सप्ताहम् जीवितावधिः उपकल्पय तत्सर्वम् तावद्यत्साम्परायिकम्। अन्तकाले तु पुरुष आगते गतसाध्वसः चिन्त्यादसङ्गशस्त्रेण स्पृहाम् देहेऽनुये च तम्। गृहात् प्रव्रजितो धीरः पुण्यतीर्थजलाप्लुतः शुचौ विविक्त आसीनो विधिवत् कल्पितासने। अभ्यसेन्मनसा शुद्धम् त्रिवृद्ब्रह्माक्षरम् परम् मनो यच्चेत् जितश्वासो ब्रह्मबीजम् अविस्मरन्। नियच्चेद्विषयेभ्योक्षान् मनसा बुद्धिसारथिः मनः कर्मभिराक्षिप्तम् शुभार्थे धारयेद्धिया। तत्रैकावयवम् ध्यायेत् अव्युच्छिन्नेन चेतसा मनो निर्विषयम् युक्त्वा ततः किञ्चन न स्मरेत् पदम् तत्परमम् विष्णोः मनो यत्र प्रसीदति। रजस्तमोऽभ्यामाक्षिप्तम् विमूढम् मनात्मनः यच्चेद्धारणया धीरो हन्ति या तत्कृतम् मलम्। यस्याम् सन्धार्यमाणायाम् योगिनो भक्तिलक्षणः आशु सम्पद्यते योग आश्रयम् भद्रमीक्षतः। राजोवाच
यथा सन्धार्यते ब्रह्मन् धारणा यत्र सम्मता यादृशी वा हरेदाशु पुरुषस्य मनोमलम्। श्रीशुक उवाच जितासनो जितश्वासो जितसङ्गो जितेन्द्रियः स्थूले भगवतो रूपे मनः सन्धारयेद्धिया विशेषस्तस्य देहोऽयम् स्थविष्टश्च स्थवीयसाम् यत्रेदम् दृश्यते विश्वम् भूतम् भव्यम् भवच्च सत् आण्डकोशे शरीरेऽस्मिन् सप्तावरणसंयुते वैराजः पुरुषो योऽसौ भगवान् धारणाश्रयः पातालमेतस्य हि पादमूलम् पटन्ति पार्ष्णि प्रपदे रसातलम् महातलम् विश्वसृजोतगुल्पौ तलातलम् वै पुरुषस्य जङ्घे द्वे जानुनी सुतलम् विश्वमूर्तेः ऊरुद्वयम् वितलम् चातलम् च महीतलम् तज्जघनम् महीपते नभस्तलम् नाभिसरो गृह्णन्ति उरस्तलम् ज्योतिरनीकमस्य ग्रीवामहर्वदनम् वै जनोऽस्य तपोरराटीम् विदुरादिपुंसः सत्यम् तु शीर्षाणि सहस्रशीर्ष्णः इन्द्रादयो बाहव आहुरुस्राः कर्णौ दिशः श्रोत्रम् अमुष्य शब्दः नासत्यदस्त्रौ परमस्य नासे घ्राणोऽस्य गन्धो मुखमग्निरिद्धः द्यौरक्षिणी चक्षुरभूत्पतङ्गः पक्ष्माणि विष्णोरहनी उभे च तद्भ्रूविजृम्भः परमेष्टिधिष्ण्यम् आपोऽस्य तालूरस एव जिह्वा छन्दांस्यनन्तस्य शिरो गृह्णन्ति दंष्ट्रायमः स्नेहकलाद्विजानी हासो जनोन्मादकरी च माया दुरन्तसर्गो यदपाङ्गमोक्षः व्रीडोत्तरोष्टो अधर एव लोभो धर्मः स्तनो अधर्मपथोऽस्य पृष्ठम् कस्तस्य मेढ्रम् वृषणौ च मित्रौ कुक्षिः समुद्रा गिरयोऽस्ति सङ्गाः नद्योऽस्य नाड्यो ततनूरुहाणि महीरुहा विश्वतनो नृपेन्द्र अनन्तवीर्यः श्वसितम् मातरिश्वा गतिर्वयः कर्मगुणप्रवाहः ईशस्य केशान् विदुरम्बुवाहान् वासस्तु सन्ध्याम् कुरुवर्य भूम्नः अव्यक्तमाहुर्हृदयम् मनश्च स चन्द्रमाः सर्वविकारकोशः विज्ञानशक्तिम् महिमामनन्ति सर्वात्मनोऽन्तःकरणम् गिरित्रम् अश्वाश्वतर्युष्ट्रगजानखानि सर्वे मृगाः पशवः श्रोणिदेशे वयांसि तद्व्याकरणम् विचित्रम् मनुर्मनीषा मनुजो निवासः गन्धर्वविद्याधरचारणाप्सरः स्वरस्मृतिरसुरानीकवीर्यः ब्रह्माननम् क्षत्रभुजो महात्मा विडूरुरङ्घ्रिश्रितकृष्णवर्णः नानाभिधाबीज्यगणोपपन्नो द्रव्यात्मकः कर्मवितानयोगः यानसौ ईश्वरविग्रहस्य यः सन्निवेशः कथितो मया ते सन्धार्यतेऽस्मिन् वपुषि स्थविष्टे मनस्वबुद्ध्या न यतोऽस्ति किञ्चित् स सर्वधीवृत्यनुभूत सर्व आत्मा यथा स्वप्नजनेक्षितैकः तम् सत्यमानन्दनिधिम् भजेत नान्यत्र सज्जेत् यत आत्मपातः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् द्वितीयस्कन्धे प्रथमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणम् गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।